श्री अनंत कोटी ब्रह्मांड नायक राजाधिराज योगिराज परब्रह्म सचितानंद सद्गुरु अवधूत चिंतन श्री गुरुदेव दत्त श्री स्वामी समर्थ महाराज की जय. श्री गणपती अथर्व शीर्ष. श्री गणेशाय नमः. ओम भद्रः कर्णेभिः शृणुयाम देवाः भद्रपश्येमाक्षभिर्यजत्रा स्थैर्यरङ्गे स्तुष्ट्वः सहस्तना भूयः व्यशेम देवहितयदायुः. ॐ स्वस्ति न इन्द्रो वृद्धस्रवः स्वस्ति न पूषा विश्ववेदः स्वस्ति न स्ताक्षो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातुः. ॐ शान्ति शान्ति शान्ति. त्वमेव प्रत्यक्षतत्त्वमसि त्वमेव केवलकर्तासि त्वमेव केवलधर्तासि त्वमेव केवलहर्तासि त्वमेव सर्वखल्विदब्रह्मासि त्वसाक्षादात्म्यासि नित्यमः. ऋतवच्मि सत्यवच्मि अवत्वामः अववक्तारः अवश्रोतारः अवदातारः अवधातारम अवानुचानमवशिष्य अवपश्चातातः अवपुरस्तात् अवोत्तरत्तात् अवदक्षिणत्तात् अवचोर्ध्वत्तात् अवाधरात्तात् सर्वतो मा पाहि पाहि समत्तात्. त्ववाङ्मयाच्चत्वचिन्मय त्वमेव वाङ्मय च स्वब्रह्ममय त्वमेव सच्चिदानन्दद्वितीयसि त्वमेव प्रत्यक्षब्रह्मासि त्वमेव ज्ञानमयो विज्ञानमयोऽसि. सर्वजगद्दितत्त्वो जायते सर्वजगद्दितत्त्वतिष्ठति सर्वजगद्दितत्त्वयि लयमेष्यति सर्वजगद्दितत्त्वयि प्रत्येति. त्वमेव भूमिरापो नलो नीलो नभः त्वमेव चत्वारि पाक्वपदानि त्वमेव गुणत्रयातीत त्वमेव स्थायत्रयातीतः त्वमेव देहत्रयातीतः त्वमेव कालत्रयातीतः त्वमेव मूलाधारस्थित्यसि नित्यः त्वमेव शक्तित्रयात्मकः त्वमेव योगिनो ध्यायन्ति नित्यमः त्वमेव शक्तित्रयात्मकः त्वमेव योगिनो ध्यायन्ति नित्यः. त्वमेव ब्रह्मात्व विष्णोस्तव रुद्रस्तव इन्द्रस्तव अग्निस्तव वायुस्तव सूर्यस्तव चन्द्रमास्तव ब्रह्मर्भुवस्वरोमः गणादिपूर्वमूर्च्छाय वर्णादि तदनन्तराः अनुस्वाराः परतराः अर्धेन्दुलसिताः तारेण रुद्धः यततत्त्वमनुस्वरूपाः गङ्कारः पूर्वरूप अकारो मध्यरूपः अनुस्वारच्छात्यरूपः बिन्दुरत्तुररूपः नादसन्धानः संहितासन्धिः सैषा गणेशविद्याः गणकऋषिः नित्रगायत्री छन्दा गणपतिदेवता. ॐ गणगणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तचतुर्हस्त पारामकुशधारी नमः. रदच वरदच हस्तेय व्रीभानमूषक ध्वजमः रक्तलम्बोदर शूर्पकर्णकः रक्तवाससम
रक्तगन्धार्णोल्पिताङ्गः रक्तपुष्पेय सुपूजितमः भक्तानुकम्पपिनदेव जगत्कारणमच्युतमः आविर्भूत च स्रष्टयादव प्रकृतेय पुरुषात्परम यवध्यायतीय यो नित्यसः योगी योगिनावरः नमो व्रातपतेय नमो गणगणपतेय नमो प्रथमपतेय नमस्ते तु लंबोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। श्री गणेशाय नमः।